एतान् अनादिगृहाय यो नमः। यो इदं ध्रुवाग्नं ओम अनादिगृहाय यो नमः। एतानि तुलसीपत्राणि एतानि तुलसीपत्राणादिगृहाय यो नमः। एतानि बेलपत्राणि ओम अनादिगृहाय यो नमः। अक्षितमक्षतम् ओम अनादिगृहाय यो नमः। जलदं धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्य ओम अनादिगृहाय यो नमः। इदम् आयुष्मणीयम् ओम अनादिगृहाय यो नमः। एक कुलेसा पुष्पांजलि ओम अनादिगृहाय यो नमः। यदि जप्तिरा ओम ससित्राम लक्ष्मण। इति जप्तिरा वर्ते चलो। इति जप्तिरा ससित्राम लक्ष्मणे यः गच्छः इति इष्टः। एतान् पाद्यादि प्रधाचमनीयं ससित्राम लक्ष्मणे यो नमः। पूर्णं पुष्पं स्वसन्नं लेपनं ससित्राम लक्ष्मणे यो नमः। दुर्विदं ध्रुवादलम् ओम ससित्राम लक्ष्मणे यो नमः। बेलपत्राणि ससित्राम लक्ष्मणे यो नमः। जलदं धूपदीप ताम्बूल यथाभाग नानाविध नैवेद्यान् ससित्राम लक्ष्मणे यो नमः। पुनः इदम् आयुष्मणीयं ससित्राम लक्ष्मणे यो नमः। एक पुलसा पुष्पांजलि ससित्राम लक्ष्मणे यो नमः। दिखे वो करेंगे। देव्ये यो नमः। ओम अर्वन्ते देव्ये यो नमः। वेदपत्राणि ओम अर्वन्ते देव्ये यो नमः। एतानि तुलसीपत्राणि अर्वन्ते देव्ये यो नमः। जलं धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्यान् ओम अर्वन्ते देव्ये यो नमः। इदम् आयुष्मणीयम् ओम अर्वन्ते देव्ये यो नमः। अक्षितमक्षतम् ओम इंद्रादिपालाय यः कक्षः यतीष्टः। एतान् पाद्यादीन् अर्घाचमनीयं पुनराचमनीयं इंद्रादिपालाय यो नमः। इदं पुष्पं स्वचन्दनं लेपनं इंद्रादिपालाय यो नमः। दुर्विदं ध्रुवादलम् ओम इंद्रादिपालाय यो नमः। एतानि तुलसीपत्राणि इंद्रादिपालाय यो नमः। जलदं धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्यान् इंद्रादिपालाय यो नमः। इदम् आयुष्मणीयम् ओम इंद्रादिपालाय यो नमः। एक कुलेसा पुष्पांजलि ओम इंद्रादिपालाय यो नमः। क्षतम् ओम ग्राम देवता यः गच्छः यतीष्टः। जलेतान् पाद्यादि अर्घाचमनीयं पुनराचमनीयं ग्राम देवताय यो नमः। पूरितं पुष्पं स्वसन्नं लेपनं ग्राम देवताय यो नमः। द्विविधं ध्रुवादलं ग्राम देवताय यो नमः। जलदं धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्यान् ग्राम देवताय यो नमः। एतानि बेलपत्राणि ग्राम देवताय यो नमः। अक्षितमक्षतं ग्राम देवताय यो नमः। एतानि पाद्यादि अर्घाचमनीयं पुराचमनीयं ग्राम देवताय यो नमः। पुनः इदम् आयुष्मणीयं ग्राम देवताय यो नमः। एक फुलसा पुष्पांजलि ओम ग्राम देवताय यो नमः। अक्षितमक्षतम् ओम इष्टदेवता यः गच्छः यतीष्टः। एतान् पाद्यादीन् अर्घाचमनीयं पुनराचमनीयं इष्टदेवताय यो नमः। पुष्पितं पुष्पं स्वसन्नं लेपनं इष्टदेवताय यो नमः। दुर्विदं ध्रुवादलम् ओम इष्टदेवताय यो नमः। बेलपत्रेतानि बेलपत्राणि इष्टदेवताय यो नमः। अक्षतमक्षतम् ओम इष्टदेवताय यो नमः। जलदं धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्यान् इष्टदेवताय यो नमः। पुनः इदम् आयुष्मणीयम् इष्टदेवताय यो नमः। एक कुलेसा पुष्पांजलि ओम इष्टदेवताय यो नमः। इदमक्षतम् ओम महासरस्वती देव्ये यः दक्षः यतीष्टः। इदमक्षतम् ओम महासरस्वती देव्ये भ्यो नमः। इदमक्षतम् ओम महासरस्वती देव्ये भ्यो नमः। एतान् पाद्यादीन् अर्घाचमनीयं तदाचमनीयं महासरस्वती देव्ये भ्यो नमः। इदमेतान् पाद्यादीन् अर्घाचमनीयं तदाचमनीयं महासरस्वती देव्ये भ्यो नमः। इदं पुष्पं स्वचन्दनं लेपनम् इदं पुष्पं स्वचन्दनं लेपनं महासरस्वती देव्ये भ्यो नमः। इदं पुष्पं स्वचन्दनं लेपनं पाँव के बाद इदं पुष्पं स्वचन्दनं लेपनं महासरस्वती देव्ये भ्यो नमः। नीचे सदा करके इदं दुर्वादलम् ओम महासरस्वती देव्ये भ्यो नमः। इदं दुर्वादलम् इदं दुर्वादलं महासरस्वती देव्ये भ्यो नमः। इदं दुर्वादलं महासरस्वती देव्ये भ्यो नमः। नवेद नवेद वहाँ पर चढ़ा हुआ है, सबको जल से बुलंद करके समर्पित करना है। एतान सब प्रसाद को थोड़ा करके वहीं पे गिराना है जो मैया के पाँव के पास में। एतान पाद्यादीन् अर्घाचमनीयं तदाचमनीयं महासरस्वती देव्ये भ्यो नमः। इदं धूपदीपताम्बूलकाभागानानि महासरस्वती देव्ये भ्यो नमः। प्रसाद को स्पर्श करना है। ओम तुभ्यं वस्तु गोविंद।